इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी श्वः कच्छक्षेत्रस्य धोर्दोस्थानस्य यात्रां विधास्यति। चाबहार जलपोतस्थान विषयकं सम्मेलनम् अद्य भविष्यति। अस्यां त्रिपक्षीय वार्तायां भारत ईरान उज्बेकिस्तान इति देशाः भागं ग्रहीष्यन्ति। कोविड 19 इति वैश्विक संक्रमणं विरुध्य भारतीयः संघर्षः प्रवर्धतेतराम्। कोरोना संक्रमण प्रतिरोधी वीराणां प्रयासेन प्रत्यावाप्तिमितिः 93.94% यावत् विवर्धिता। भारतीय रिजर्व बैंक द्वारा आरटीजीएस इति धनप्रेषण सौविध्यं दिवानिशं प्रदास्यते। अपि च केन्द्रशासिते जम्मू कश्मीरे समायोज्यमाणस्य जनपद विकास परिषदः निर्वाचनानां षष्ठं चाक्रिकं मतदानं ह्यः शान्तिपूर्णरीत्या सम्पन्नतां गतम्। कोरोना महामार्याः विरुद्धं देशः ऐक्यभावनया युध्यति। भवन्तोऽपि अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदौर्यं परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। प्रधानमन्त्री नरेन्द्रमोदी श्वः कच्छक्षेत्रस्य धोर्धोस्थानस्य यात्रां विधास्यति। प्रधानमन्त्री नैकेषां विकासकार्यक्रमाणां परियोजनानां च आधारशिलां संस्थापयिष्यति। एतासु परियोजनासु नवीकरणीय ऊर्जा, उद्यानं, स्वचालित दुग्ध संयन्त्रं प्रभृतयः परियोजनाः सन्ति। गुजरातराज्यं समुद्रीय जलस्य पातुं योग्यं जले परिवर्तनक्रमे महान्ति कार्याणि विदधाति। चाबहार जलपोतस्थान विषयकं सम्मेलनम् अद्य भविष्यति। अस्यां त्रिपक्षीय वार्तायां भारत ईरान उज्बेकिस्तान इति देशाः भागं ग्रहीष्यन्ति। अनया वार्तया व्यापारिणः व्यापार समुदायाश्च लाभान्विताः भविष्यन्ति। उज्बेकिस्तान देशम् अतिरिच्य केन्द्रीय एशिया देशाः अपि अस्यां स्वरुचिं प्रदर्शितवन्तः। विदेशमन्त्रिणा निगदितं यत् भारतं अन्यैः राष्ट्रैः साकं पारस्परिकं सुसम्बन्धं प्रदर्शयति। उपराष्ट्रपतिना एम वेंकैया नायडुना प्रत्यपादि यत् आतंकवादं लोकतन्त्राय हानिकरं विद्यते। विश्वसमुदायेन ऐक्यभावना पुरस्सरं आतंकवाद पोषक राष्ट्राणां विरुध्य पदक्षेपः समुत्थापनीयः। ह्यः अस्य शताब्दस्य प्रथमे वर्षे दुरापादितं आतंकवादिनां संसद्भवन आक्रमण कुकृत्यं स्मरन् एकस्मिन् फेसबुक आलेखे उपराष्ट्रपतिः अलिखत् कुकृत्यमिदं कदापि न विस्मर्तुं शक्यते। कोविड 19 इति वैश्विकं संक्रमणं विरुध्य भारतीयः संघर्षः प्रवर्धतेतराम्। भारते अनारतं प्रत्यावाप्तिमितौ परिष्कारो जाजायते। संक्रमण प्रतिरोधी वीराणां प्रयासेन प्रत्यावाप्तिमितिः 93.94% यावत् विवर्धिता। भारतीय रिजर्व बैंक द्वारा आरटीजीएस धनप्रेषण सौविध्यं दिवानिशं प्रदास्यते। एकस्मिन् ट्वीटालेखे भारतीय रिजर्व बैंक अध्यक्षः शक्तिकांत दासः इदं अघोषयत् यत् अधुना आरटीजीएस धनप्रेषण सौविध्यस्य लाभः दिवानिशं सर्वदा उपलब्धं भविष्यति। तेनोक्तं यत् भारतं डिजिटल माध्यमानां द्वारा धनप्रेषणं स्वीकरणं च वर्धापयितुं प्रयतते। केरलायाम् अद्य स्थानीय निकाय निर्वाचनानां अन्तिम चरणं समायोज्यते। अस्माकं वार्ताहरेण संसूचितं यत् मतदानं प्रातः 7 वादने प्रारभते। ऐदं प्राथम्येन केन्द्रशासिते जम्मू कश्मीरे समायोज्यमाणस्य जनपद विकास परिषदः निर्वाचनानां षष्ठं चाक्रिकं मतदानं ह्यः शान्तिपूर्णरीत्या सम्पन्नतां गतम्। अस्मिन् षष्ठमे चक्रे 31 आसनेषु मतदानं अनुष्ठितम् अस्ति, यस्मिन् 45.2% प्रत्याशिनां भाग्यनिर्णयो निर्वाचनपेटिकायां समाविष्टो अस्ति। इति वार्ताः।